ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वङ्ग्वातीतं गगनसदृशं तत्त्वमस्यादिलक्षम् एकं नित्यं विमलमचलं सर्वधिसाक्षिभूतं भावातीतम् त्रिगुणरहितं सद्गुरुं तं न ध्याये श्रीगुरुमाणसं मणिमयं पाद्यं सुतीर्थोदकम् अर्घ्यं गन्धसुमाल्यमाचमनकं गङ्गाजलैरर्पितं स्नानं पौरुषरुद्रसुक्तसले श्वेताम्बरं भूषणं मुक्ताशुक्तिसुवर्णचन्दनमिदम् श्वेतं सुपुष्पं वरं धूपं सहितं नैवेद्यकं सुन्दरं भक्षं पञ्चविधं फलं बहुविधं ताम्बूलकं दक्षिणां कर्पूरं सुमनाञ्जलिभ्रमणकं पादाम्बुजे वन्दनं भक्त्या गायननृत्यनादरुचिरं राजोपचारादिकम् सर्वमानसु करबितम सुकृधे स्वीकृत्य सिद्धेश्वर मच्छोकं यै बालके गुरु दयात् मामुद्धर ज्ञानत माता त्वं च पिता सघा सुरदयपि स्वामिं च त्वम्मे गुरु क्षन्तव्यासकला परादनिमहा पूजानभिज्ञस्यमे त्रिकालमानसिं पूजाम गुरोर्भक्त्या प्रदेत्य सांग पूजा फलम तस्मै ददाति श्री गुरु इति श्री परम पूज्य वासुदेवानंद सरस्वती विराजितम मानस पूजा स्तोत्र संपूर्ण श्री आनंद गोडी ब्रह्मा नारायण राजा हिरायो हिराज श्री सद्गुरु अकबरपुर स्वामी समर्थ महाराज की जय आवध उदहिंदर श्री गुरुदेव दत्त गोपाल कृष्ण भगवान की जगदम्बयोस्